केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्तस्वाध्यायपीठस्य शृङ्गेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्यायपाठः ध्वनिपाठः। श्री गुरुभ्यो नमः। स्वागतं सर्वेभ्यः। इदानीं सामान्यालङ्कारं पश्यामः। समानानां भावः सामान्यम् इति सामान्यपदस्य व्युत्पत्तिः भवति। किन्तु प्रकृतस्य प्रस्तुतस्य अन्येन सह सदृशैः गुणैः तादात्म्यम् अत्र सामान्यं। यतोहि लक्षणम् अन्यत्, व्युत्पत्तिः अन्या। अत्र प्रकृतस्य अन्यस्य च भिन्नत्वेन प्रतीतिर्नास्ति, अतः समानता प्रतीयते। एवं सामान्यम् इति व्युत्पत्तिरपि अत्र घटते। अत्र अन्यपदस्य उपमानम् इत्यर्थः नास्ति, प्रकृतभिन्नं वस्तु इत्येव अर्थः। यतोहि वक्ष्यमाणोदाहरणे चन्द्रिका अपि प्रकृता एव, अग्रे वक्ष्यति तत् उदाहरणम्। एवञ्च वर्णनीयं वस्तु प्रकृतं प्रस्तुतमित्यर्थः। प्रस्तुतात् भिन्नम् अन्यत्। तयोः तुल्यगुणतया भेदाग्रह एव सामान्यं, भेदस्य अग्रहः, भेदप्रतीतिः न भवति इत्यर्थः। दर्पणकारः विश्वनाथः सामान्यस्य लक्षणम् एवं वदति। सामान्यं प्रकृतस्यान्यतादात्म्यं सदृशैः गुणैः इति। अत्र सामान्यमिति लक्ष्यं, शिष्टं नाम अवशिष्टं सर्वं लक्षणं। प्रकृतस्य नाम वर्णनीयस्य, अन्येन प्रस्तुतभिन्नेन सह तादात्म्यं भेद अग्रहः। भेदस्य अग्रहे कारणं वदति सदृशैः गुणैः इति। गुणाः प्रस्तुत अप्रस्तुतगताः, तेषां सादृश्यम्। एतेषां सादृश्यात् प्रस्तुतस्य अभ्यस्य च अन्यस्य च, प्रस्तुतस्य अन्यस्य च भेद अग्रहः जायते। ग्रहः न जायते इत्यर्थः। भेदं न गृह्यते। अस्य अन्वयः एवं भवति। सदृशैः गुणैः प्रकृतस्य अन्यतादात्म्यं सामान्यम् इति। सदृशैः नाम तुल्यैः गुणैः, श्वेतादिभिः वर्णैः, प्रकृतस्य वर्णनीयस्य वस्तुनः अन्येन अवर्णनीयेन प्रकृतभिन्नेन वस्तुना सह तादात्म्यं, भेदस्य अग्रहः सामान्यं नाम अलङ्कारः भवति। तादात्म्यं नाम अभेदः, स एव भेद अग्रहः इति पदेन अत्र निर्दिष्टः। उपमानोपमेयोः तादात्म्ये एव रूपकं भवति। अत्र द्वयोः वस्तुनोः उपमानोपमेयभावः नास्ति। तेन भेदः कः भवति इति अग्रे उदाहरणे वक्ष्यते। मल्लिकाचितधम्मिल्लः दम्मिल्लाः चारुचन्दनचर्चिताः अविभाव्या सुखं यान्ति चन्द्रिका स्वभिसारिकाः इति अस्ति। मल्लिकाचितधम्मिल्लाः चारुचन्दनचर्चिताः अभिसारिकाः चन्द्रिकासु अविभाव्याः सुखं यान्ति। इदं तु वेश्यानां वर्णनं भवति। वेश्याः रात्रावेव पुरुषान् अभिगच्छन्ति। तत्र पुरुषगृहं प्रति गच्छन्तीः अन्ये न पश्येयुः। तत्र उपायः अत्र वर्णितः। मल्लिकाभिः श्वेतकुसुमविशेषैः चिताः अलङ्कृताः धम्मिल्लाः संयतकचाः केशाः इत्यावत् यासां ताः। तथा चारुणा सुगन्धिना चन्दनेन चर्चिताः अलङ्कृताः अभिसारिकाः चन्द्रिकासु अविभाव्याः अन्यैः अज्ञाताः सुखं यान्ति, रमणगृहं यान्ति इति। अत्र मल्लिकाकुसुमैः शिरसि श्वेतवर्णः, चन्दनेन देहे श्वेतवर्णः। मल्लिकाकुसुमैः शिरसि श्वेतवर्णः अस्ति, चन्दनलेपनकारणात् देहः अपि श्वेतवर्णः जातः इति प्रस्तुते सर्वत्र श्वेतवर्णः वर्तते। अन्यद्वस्तु चन्द्रिका, ता अपि श्वेतवर्णाः इति अवधेयम्। अत्र अभिसारिकाः वर्णनीयत्वेन प्रस्तुताः। प्रस्तुतादन्यद्वस्तु चन्द्रिका। एते च अभिसारिकाः चन्द्रिका अभिन्नत्वेन अपरिचिताः इति प्रतीयन्ते। अत्र सदृशः गुणः श्वेतवर्णः। धम्मिल्ला संयता कचा इति अमरकोशे अस्ति। ननु सदृशैः गुणैः तादात्म्यं मीलितालङ्कारे वर्तते, सामान्ये च वर्तते।
अनयोः मिथः भेदाभावात् अन्यतरेण अलङ्कारेण भाव्यम् न अलङ्कारद्वयम् आवश्यकम्। अत्र उच्यते मूले मीलितम् उत्कृष्टगुणेन निकृष्टगुणस्य तिरोधानम् इह तु उभयोः तुल्यगुणतया भेदाग्रहः इति। इदम् अत्र तात्पर्यं भवति मीलिते प्रकृताप्रकृतगुणयोः उत्कृष्टनिकृष्टभावः अस्ति। तत्र उत्कृष्टगुणेन निकृष्टगुणस्य तिरोधानं विषयः भवति। सामान्ये तु उभयोः प्रकृताप्रकृतयोः तुल्यगुणता। अत एव सामान्यमिति अन्वर्थं नाम। अर्थात् मीलिते उत्कृष्टगुणेन निकृष्टगुणस्य तिरोधानं भेदाग्रहः, सामान्ये समान गुणतया भेदाग्रहः भवति। अग्रे तद्गुणालङ्कारः। इदमिदानीं सामान्यालङ्कारः दृष्टः खलु अस्माभिः। सः गुणघटितालङ्कारः अयमपि तथैव तद्गुणालङ्कारः। तस्योत्कृष्टगुणस्य वस्तुनः उत्कृष्टगुणः अस्मिन्निति तद्गुणः। तत्पदेन उत्कृष्टगुणं वस्तु गृह्यते। उत्कृष्टगुणाः अस्य सन्ति इति उत्कृष्टगुणं किञ्चित् वस्तु, तस्य उत्कृष्टगुणस्य गुणः श्वेतादिः अन्यस्मिन् वस्तुनि वर्णितं चेत् तद्गुणालङ्कारः भवति। अन्यस्मिन् विद्यमानः गुणः निकृष्टगुणः भवेत्। दर्पणकारः विश्वनाथः तद्गुणम् एवं लक्षयति। तद्गुणस्वगुणत्यागात् गुणग्रहः इति। स्वगुणत्यागात् अत्युत्कृष्टगुणग्रहः तद्गुणः इति अन्वयः। स्वस्य अपकृष्टगुणवतः यः गुणः श्वेतादिः तस्य त्यागात् त्यजनात् अत्युत्कृष्टगुणस्य अन्यत्र विद्यमानस्य ग्रहः स्वीकरणं तद्गुणः। अत्र वस्तुद्वयं भवेत्। एकस्मिन् वस्तुनि उत्कृष्टगुणः, अपरस्मिन् वस्तुनि अपकृष्टगुणः। तत्र यस्मिन् अपकृष्टगुणः अस्ति तस्य परित्यागः प्रथमं क्रियते। अथ उत्कृष्टगुणवतः वस्तुअन्तरात् उत्कृष्टगुणस्य स्वीकारः। एवं वर्णितश्चेत् तद्गुणालङ्कारः भवति। तस्य उदाहरणमेवमस्ति। जगादवनदच्छद्म पद्मपर्यन्तपातिनः नयन् मधुलिह श्वैत्यम् उदग्रदशनांशुभिः इति। उदग्रदशनांशुभिः वदनच्छद्म पर्यन्तपातिनः मधुलिहः श्वैत्यं नयन् जगाद। शिशुपालवधे द्वितीयसर्गे इदं पद्यं वर्तते। बलरामः कर्ता। उदग्राः उत्कटाः ये दशनानां दन्तानाम् अंशवः किरणाः तैः किरणैः वदनं मुखं वदनच्छद्म वदनव्याजं वदनच्छद्मरूपं पद्मं कमलं। तस्य वदनच्छद्म पद्मस्य पर्यन्ते समीपे इत्यर्थः। पतन्ति तच्छीलाः वदनच्छद्म पद्मपर्यन्तपातिनः तान् मधुलिहः भ्रमरान् श्वैत्यं वर्णतां नयन् प्रापयन् जगाद उवाच बलरामः वक्तुं प्रारभत। तथा तस्य वदनगन्धं पद्मरूपत्वात् मधुशङ्कया मधु पातुं च वदनं परितः भ्रमराः आगताः। ते कृष्णवर्णाः, दशनांशवस्तु श्वेताः। एवञ्च दशनकिरणेषु विद्यमानः यः श्वेतगुणः सः भ्रमरेषु पतितः इति तेऽपि श्वेतगुणयुक्ताः जाताः। अत्र स्वशब्देन भ्रमराः गृह्यन्ते। तेषां गुणः कृष्णः। तस्य त्यागेन उत्कृष्टगुणः दशनांशुगुणः श्वेतगुणः। तस्य श्वेतगुणस्य ग्रहः अत्र वर्णितः इति तद्गुणालङ्कारः भवति। ननु मीलितेऽपि उत्कृष्टापकृष्टगुणौ स्तः। उत्कृष्टगुणेन अपकृष्टगुणस्य तिरोधानं च अस्ति। अतः मीलितसामान्ययोः कः भेदः? अत्र उच्यते मीलिते गुणत्यागेन गुणग्रहणं नास्ति, अपि तु उत्कृष्टगुणवता वस्तुना अपकृष्टगुणवतः वस्तुनः आच्छादनमेव। अर्थात् गुणकृतं प्रकृतस्य वस्तुनः वस्तुअन्तरेण आच्छादनं मीलितम्। आच्छादकं वस्तु आच्छाद्यं वस्तुअन्तरं तत्र निमित्तं भवति गुणः। तद्गुणे तु वस्तुअन्तरगुणेन आक्रान्तता प्रतीयते।
अतः आच्छाद्याच्छादकभावः गुणयोरेव। एवमेव तद्गुणालङ्कारः यथा वर्तते तथैव अतद्गुणालङ्कारः इत्यपि अस्ति। अयमपि गुणघटितः अलङ्कारः। न तद्गुणः अतद्गुणः इति व्युत्पत्तिः, अर्थात् तस्य गुणस्य अस्वीकारः अतद्गुणः, तद्गुणे तु तस्य गुणस्य स्वीकारः भवति। अत्र तु अस्वीकारः इति तद्गुणस्य प्रतिद्वन्द्वी अतद्गुणालङ्कारः। किञ्चित् वस्तु उत्कृष्टगुणवतः वस्तुनः समीपे वर्तते, परन्तु तद्वस्तु उत्कृष्टगुणं न स्वीकरोति चेत् अतद्गुणालङ्कारः भवेत्। उत्कृष्टगुणग्रहणे हेतुरस्ति, परम् उत्कृष्टगुणः न गृह्यते। विश्वनाथकविराजः अतद्गुणम् इत्थं लक्षयति: तद्रूपाननुहारस्तु हेतौ सत्यपि अतद्गुणः इति। तु हेतौ सति तद्रूपाननुहारः अतद्गुणः इति अन्वयः भवति। अत्र लक्ष्यं भवति अतद्गुणः, अवशिष्टं लक्षणं। तु शब्दः तद्गुणात् भेदद्योतकः अस्ति। तत् पदम् उत्कृष्टगुणवस्तुरूपम्, अननुहारः अस्वीकरणम्, एवञ्च हेतौ कारणे सति तद्रूपस्य उत्कृष्टरूपवत् उत्कृष्टगुणस्य अननुहारः अस्वीकरणम् अतद्गुणः। शास्त्रकाराः अन्यस्मात् अन्यस्य भेदं प्रतिपादयितुं भेदद्योतकं तु शब्दं स्वीकुर्वन्ति। अत्र लक्षणेऽपि तु शब्दः अतद्गुणालङ्कारस्य तद्गुणालङ्कारात् भेदं द्योतयितुं प्रयुक्तः तु शब्दः। तद्गुणालङ्कारे रूपगुणग्रहणम्, अत्र अतद्गुणे रूपगुण अग्रहणम् इति भेदः। हेतुः तत्र उत्कृष्टवस्तुसमीपं भवति, एवञ्च किञ्चिद् वस्तु उत्कृष्टगुणवस्तुनः समीपे वर्तते, तथापि उत्कृष्टगुणः वस्तुवन्तरं न सङ्क्रमते चेत् अतद्गुणालङ्कारः भवति। तस्य उदाहरणं: हन्त सान्द्रेण रागेण भृतेऽपि हृदये मम, गुणगौरनिषण्णोऽपि कथं नाम न रज्यसि। गुणगौर सान्द्रेण रागेण भृतेऽपि मम हृदये, निषण्णः अपि कथं नाम न रज्यसि। हन्त इति अन्वयः। गुणेन दाक्षिण्यादि गुणजन्ययशसा, गौरश्वेतवर्ण इति नायकं प्रति सम्बोधनं। सान्द्रेण निबिडेन, रागेण अनुरागेण रक्तवर्णेन इति श्लेषः भवति। भृतेऽपि पूर्णेऽपि, अत्र अपिः वाक्यालङ्कारे भवति। मम मत्सम्बन्धिनी, हृदये चित्ते, निषण्णः स्थितः, अपि अनुपस्थाने न इयं चर्चा इति अपि शब्दार्थः। कथं नाम, नाम इति प्रश्ने, न रज्यसि, न अनुरक्तः असि, न रक्तवर्णः असि इति श्लेषः। हन्त इति खेदे भवति। अत्र श्लेषवशात् अनुरागरक्तवर्णयोः अभेदाध्यवसायः वर्तते। अत्र नायिकायाः हृदयं रक्तवर्णं, तद् अधिवसति श्वेतवर्णः नायकः। अतः उत्कृष्टगुणवस्तुसन्निधानरूपः हेतुः वर्तते। अयं हेतुः नायिकाहृदयगतगुणग्रहणे, तथापि नायकः रक्तवर्णः न भवति इति वर्णितम्। शुक्लगुणस्य रक्तगुणयोगेन रक्तत्वम् उचितं, परं तथा न सम्भवति इति अतद्गुणः। अर्थात् हेतौ सत्यपि तद्रूपस्य नायिकाहृदयगतरक्तवर्णस्य नायकेन अननुहारः अत्र उपवर्णितः। अन्यदपि उदाहरणं ददाति। गाङ्गमम्बु सितमम्बु यामुनं, कज्जलाभम् उभयत्र मज्जतः, राजहंस तव सैव शुभ्रता, चीयते न चापचीयते। राजहंस गाङ्गम् अम्बु सितं, यामुनम् अम्बु कज्जलाभम्, उभयत्र मज्जतः तव सा एव शुभ्रता, न चीयते न च अपचीयते। गंगा
यमुनस्सम्बन्धित्वाद् आपेक्षिकं प्रकृतत्वमवलम्ब्य राजहंसं प्रति कस्यचित् उक्तिरियं। हे राजहंस, गाङ्गं गङ्गासम्बन्धी, गङ्गायाः अम्बु जलं, सितं श्वेतवर्णयुक्तं, यामुनं यमुनासम्बन्धी, यमुनायाः अम्बु जलं, कज्जलं कृष्णवर्णम्, उभयत्र गङ्गायमुनयोः मज्जतः स्नानं कृतवतः तव राजहंसस्य सा एव शुभ्रता पूर्वं विद्यमानं श्वैत्यम् एव न चीयते, न वर्धते, न अपचीयते, न नश्यति। अत्र शुक्लवर्ण गङ्गाजल कृष्णवर्ण यमुनाजलसन्निधाने सत्यपि हंसः गङ्गाजले विद्यमानं श्वेतगुणं यमुनाजले विद्यमानं कृष्णगुणं वा न स्वीकरोति इति वर्णनात् अतद्गुणालङ्कारः भवति। ननु अत्र स्वगुणग्राहिणः अपरगुण अग्राहिणः कस्यचित् पुरुषस्य प्रतीतेः अप्रस्तुतप्रशंसा अत्र अलङ्कारः। यतोहि अप्रस्तुतात् प्रस्तुतस्य प्रतीतिः अप्रस्तुतप्रशंसा। अत्र उत्तरदान असमर्थं हंसं सम्बुद्ध्य कथनात् तत् वृत्तान्तम् अप्रस्तुतमित्येव गण्यते। तेन प्रस्तुतस्य कस्यचित् पुरुषस्य प्रतीतिः इति अप्रस्तुतप्रशंसा। कथमत्र तद्गुणः? अत्र उच्यते गङ्गायमुनापेक्षया हंसस्य आपेक्षिकं प्रकृतत्वं विधाय गाङ्गयामुनजलगतं रूपाग्रहणम् अवलम्ब्य अतद्गुणं स्वीकृतम्। ननु कारणे सति कार्यानुत्पत्तिः विशेषोक्तिः अत्र अलङ्कारः। तत् कथं तद्गुणः? अर्थात् उत्कृष्टगुण वस्तुसामीप्यरूपे कारणे सत्यपि उत्कृष्टगुणस्वीकाररूपं कार्यं न जायते इति विशेषोक्त्या अतद्गुणस्य चारितार्थ्यं न अतद्गुणः पृथगलङ्कारत्वेन स्वीकरणीयः। अत्र उच्यते विशेषोक्तौ कारणे सति कार्य अनुत्पत्तिः चमत्कारजनिका। अत्र तु गुण अग्रहणरूपविशेषचमत्कारकः। एवम् अनयोः भेदः कल्पनीयः। ननु नायिकाहृदयादिगतकारणगुणस्य विरुद्धः तत्सम्पृक्तनायकादिगुणस्य गुणगत नायिकादिगतकार्यगुण इति विषमालङ्कार एव अयमस्तु। किम् अलङ्कारान्तरेण अतद्गुणस्य स्वीकारः इति पृच्छते पूर्वपक्षिभिः। तस्य उत्तरमेवमस्ति। गुणान्तरोत्पत्तिरेव विषमालङ्कारे बीजम्। अर्थात् कार्यस्य कारणगुणविरुद्धगुणोत्पत्तावेव विषमालङ्कारः भवति। अत्र तु कार्यस्य कारणगुणविरुद्धगुणोत्पत्त्यभावः विषयः इति अतद्गुण विषमालङ्कारयोः स्पष्टः वर्तते भेदः। अग्रे सूक्ष्मालङ्कारः। तत्र गुणसम्बन्धिनः कतिचन अलङ्काराः सन्ति। तत्र इदमिदानीं भवद्भिः केचन अलङ्काराः द्रष्टाः। इतः परं तद् भिन्नं सूक्ष्मालङ्कारं पठिष्यन्ति भवन्तः। सूक्ष्म इत्यस्य पदस्य अर्थः भवति स्थूलमतिभिः असंलक्ष्यः इति। सः अस्तीति, अत्र अस्तीति सूक्ष्मम्। विश्वनाथकविराजः सूक्ष्मालङ्कारम् एवं लक्षयति।
संलक्षितस्तु सूक्ष्मोऽर्थः आकारेण इंगितेन वा कयापि सूच्यते भंग्या यत्र सूक्ष्मं तदुच्यते इति। यत्र तु आकारेण इंगितेन वा संलक्षितः सूक्ष्मः अर्थः कयापि भंग्या सूच्यते तत्तु सूक्ष्मम् इत्युच्यते। यस्मिन् वाक्ये तु इति वाक्यालङ्कारे आकारेण असाधारणधर्मेण आकृतिविशेषेण इंगितेन विदग्धचेष्टारूपया क्रियाभंग्या वा अन्यतरेण संलक्षितः सूक्ष्मः अर्थः कयापि भंग्या चेष्टया सूच्यते चेत् तत् सूक्ष्मम् उच्यते। सूक्ष्मस्यार्थस्य भंग्यन्तरेण सूक्ष्मम् इति यावत् तस्य तात्पर्यं भवति। तस्य समन्वयं पश्यामः किञ्चित् उदाहरणवाक्ये। वक्त्रस्यन्दि स्वेदबिन्दुप्रबन्धैः दृष्ट्वा भिन्नं कुङ्कुमं कापि कण्ठे पुंस्त्वं तन्व्याः व्यञ्जयन्ती वयस्या स्मित्वा पाणौ खड्गलेखां लिलेखा। कापि वयस्या नाम सखी इत्यर्थः। वक्त्रस्यन्दि स्वेदबिन्दुप्रबन्धैः भिन्नं कुङ्कुमं कण्ठे दृष्ट्वा स्मिता तन्व्याः पुंस्त्वं व्यञ्जयन्ती पाणौ खड्गलेखां लिलेखा इति अस्ति। काचिन् नायिकां दृष्ट्वा तत्सख्याः प्रवृत्तिमाः वक्त्री इति। कापि वयस्या सखी वक्त्रस्यन्दि स्वेदबिन्दुप्रबन्धैः वक्त्रात् स्यन्दिनः पतन्तः ये स्वेदानां घर्मजलानां बिन्दवः गणाः तेषां प्रबन्धैः नाम समूहैः कृत्वा। पुनः भिन्नं नाम व्याप्तं। कुङ्कुमं काश्मीरवर्णा कण्ठे गले दृष्ट्वा अवलोक्य स्मित्वा मन्दहासं कृत्वा। तन्व्याः नाम नायिकायाः पुंस्त्वं पुरुषत्वं व्यञ्जयन्ती सूचयन्ती पाणौ हस्ते खड्गलेखां नाम खड्गचित्रं लिलेखा लिखितवती। नायिकायाः कण्ठे वदनस्यन्दि स्वेदबिन्दुकृतं कुङ्कुमलेपनं दृष्ट्वा सखी नायिकायाः पुंस्त्वं द्योतयितुं खड्गं लिखितवती। यतो हि सुप्तोत्थितायाः कण्ठे कुङ्कुममिश्रितं स्वेदजलं न स्यात् अपि तु सुरतोत्थितायाः एव तथा भवति इति सूचयितुं तथा कृतम्। अत्र आकारेण आकारः नाम एतत् चिह्नं भवति खलु देहस्य आकारः एवम् इत्यादि सूक्ष्मार्थस्य व्यञ्जनमस्ति। नायिकायाः प्रकृत्या आकृत्या कण्ठे कुङ्कुमभिन्नादिकरूपया संलक्षितः सूक्ष्मः अर्थः पुंस्त्वं तद्व्यञ्जयितुं भङ्ग्या खड्गचित्रं लिखितवती। अत्र सुरते पुरुषायितस्य व्यङ्ग्यत्वम्। पुनः इंगितेन सूक्ष्मार्थः ज्ञायते इत्येतत् कथम्? संकेतकालमनसं विटं ज्ञात्वा विदग्धया हसन्नेत्रार्पिताकूतं लीलापद्मं निमीलितम्। विदग्धया संकेतकालमनसं प्रति ज्ञात्वा नेत्रार्पिताकूतं हसत् लीलापद्मं निमीलितम्। संकेतकालमनसं विटं ज्ञात्वा कस्याश्चन नायिकायाः प्रवृत्तिः इयं
सङ्केतकालमनसमित्यादि विदग्धया सा विदग्धा इत्युक्ते समर्था तया सङ्केतकालमनसं कुत्र आगन्तव्यम् इति सङ्केतः तस्य कालः नाम समयः तत्र मनः यस्य तं विटं कामुकं ज्ञात्वा अधिगत्य हसत् विकसत् लीलापद्मं हस्तस्थितं क्रीडाकमलं निमीलितं मुकुलीकृतं विटः भ्रूविक्षेपादिना सङ्केतकालं पृच्छति सति ज्ञात्वा विदग्धा नायिका लीलापद्मं मीलितवती एवञ्च यदा पद्मं निमीलितं भवति तदा तया सङ्केतस्थानम् आगन्तव्यम् इति प्रतीयते स च कालः सायङ्कालः मूले तु रजनीकालः इति उक्तम् अत्र विटस्य भ्रूविक्षेपादिना इङ्गितेन लक्षितः सूक्ष्मः अर्थः सङ्केतकालविषयकः भङ्ग्या लीलापद्मनिमीलनरूपया सूचितः अग्रे व्याजोक्तिः अलङ्कारः उद्भिन्नस्य वस्तुनः प्रकाशनं सूक्ष्मालङ्कार इति ज्ञातम् अस्माभिः सर्वैः अधुना उद्भिन्नस्य वस्तुनः गोपनं यत्र क्रियते सः अलङ्कारः कश्चन भवति तस्य अलङ्कारस्य नाम व्याजोक्तिः इति व्याजात् उक्तिः कथनं व्याजोक्तिः कारणान्तरात् उद्भिन्नस्य कस्यचन कार्यस्य व्याजरूपात् कारणान्तरात् उद्भिन्नत्वकथनम् इति भवति दर्पणकारः विश्वनाथः व्याजोक्तिम् एवं लक्षयति व्याजोक्तिर्गोपनं व्याजात् उद्भिन्नस्यापि वस्तुनः इति व्याजात् उद्भिन्नस्यापि वस्तुनः गोपनं व्याजोक्तिः अत्र व्याजोक्तिः इति लक्ष्यं शिष्टं सर्वमपि लक्षणं भवति व्याजात् कारणान्तरोद्भावनच्छलात् उद्भिन्नस्य अत्र अपिः नाम वाक्यालङ्कारे कार्यादिना व्यक्तीभूतस्य वस्तुनः वृत्तान्तादेः व्याजात् गोपनं व्याजोक्तिः भवति उदाहरणं शैलेन्द्रप्रतिपाद्यमान गिरिजाहस्तोपगूढोल्लसत् रोमाञ्चादिविसंस्थुलाखिल विधिव्यासङ्गभङ्गाकुला हा शैत्यं तुहिनाचलस्य करयोरित्यूचिवान् सस्मितं शैलान्तःपुरमातृमण्डलगणैः द्रष्टः अवताद्वः शिवः शैलेन्द्र प्रतिपाद्यमान गिरिजाहस्तोपगूढोल्लसत् नाम सम्पूर्ण पूर्वार्ध अस्य पद्यस्य हा शैत्यं तुहिनाचलस्य करयोः इति सस्मितम् ऊचिवान् शैलान्तःपुरमात्रमण्डलगणैः द्रष्टः शिवः वः अव्यात् शिवपार्वतीस्वयंवरे शिवं स्तौति कविः शैलेन्द्रेण नाम हिमालयेन प्रतिपाद्यमानस्य दीयमानस्य गिरिजाहस्तस्य पार्वतीकरस्य उपगूहेन सम्पर्केण उल्लसन् प्रादुर्भवन् यः रोमाञ्चादिः पुलककम्पनादिः तेन विसंस्थुलः अन्यथा भूतः यः अखिलविधिव्यासङ्गस्य समस्तवैदिकक्रियासम्बन्धस्य भङ्गः तेनाकुलः व्याकुलः शिवः हा शैत्यं तुहिनाचलस्य नाम हिमाचलस्य करयोः हस्तयोः इति सस्मितम् ऊचिवान् शिवः शैलान्तःपुरे हिमालयस्यान्तःपुरे ये मातृमण्डलगणाः भवन्ति तैः दृष्टः अवलोकितः शिवः नाम शङ्करः वः युष्मान् अवतु रक्षतु विवाहसमये पार्वतीहस्तस्पर्शेन शिवे रोमाञ्चादि जातः तत्कारणं गोपयितुं शिवः वदति हा शैत्यम् इति
एवञ्च कारणं हिमालयस्पर्श इत्यन्ये चिन्तयन्ति। एवं रूपेण मातृमण्डलवर्गैः द्रष्टः शिवः युष्मान् पालयतु इति तात्पर्यम्। अत्र रोमाञ्चादिना कार्येण उद्भिन्नः स्वकीयोद्भावविशेषः शैत्यरूपकारणान्तरोद्भावेन शिवेन वर्णितः। प्रकृतगोपनेन अप्रकृतोद्भावनं प्रथमापहृतिः अलङ्कारः। स एव अत्र भवतु। यतोहि प्रकृतगोपनम् अप्रकृतोद्भावनं च वर्तते। अत्र उच्यते न हि अत्र अपह्रमकारणः विषयस्य अभिधानम्, अभिहितस्य विषयस्य अन्यथा स्थापने प्रथमापहृतिः भवति। अत्र पुनः विषयः गोपनकारिभिन्नेन कार्यादिना विषयः व्यज्यते। ननु अत्र द्वितीयापहृतिः शङ्कनीया। तस्याः लक्षणं तु गोपनीयं कमप्यर्थं द्योतयित्वा कथञ्चन इति अस्ति। यदि श्लेषेण अन्यथा वा अन्यथयेत् सा अपहृतिर्भवति इति। एवञ्च अत्र गोपनीयं वस्तु पार्वतीकरस्पर्शं जन्यं तस्मात् जन्यं पार्वतीकरस्पर्शजन्यम् इत्यर्थः। रोमाञ्चादि गोपयित्वा हिमालयकरस्पर्शजन्यं मुक्ताम्। अत्र उच्यते एवं द्वितीय अपहृतौ गोपनं नाम अभिधानमित्यर्थः। अत्र गोपनकृता गोपनीयं नाभिधीयते इति न द्वितीयापहृतिः भेदः। अत्रैव अपहृतिप्रकरणे उक्तं गोपनकृता गोपनीयस्यापि विच्छित्तेः प्रथमम् अभिहितत्वात् व्याजोक्तेः इति। गोपनीयस्यापि प्रथमम् अभिहितत्वात् व्याजोक्तेः। एवम् अद्यतने पाठे मुख्यतया गुणावलम्बिनः अलङ्काराः निरूपिताः। ते च सामान्यं तद्गुणः अतद्गुणः इति। अथ अलङ्कारद्वयं प्रतिपादितं, तच्च सूक्ष्मं व्याजोक्तिश्च। द्वयोः वस्तुनोः समगुणयोगात् तादात्म्यप्रतीतिः सामान्यं भवति। तत्ते उदाहरणे वेश्यानां चन्द्रिकायाश्च श्वेतवर्णत्वेन तादात्म्यं प्रतीयते। तद्गुणे च निकृष्टगुणपरित्यागेन उत्कृष्टगुणस्य ग्रहणम्। अतादृशः तद्गुणस्य प्रतिद्वन्द्वी, तत्र परगुणः न स्वीक्रियते। एवं सूक्ष्म इत्यस्य अलङ्कारस्य सूक्ष्म अर्थस्य केनचित् व्याजेन प्रकाशनं भवति। व्याजोक्तिः नाम तद्भिन्नस्य वस्तुनः व्याजात् गोपनं भवति। अग्रे स्वभावोक्त्यादि अलङ्कारान् पश्यामः अग्रिमे भागे। शुभवरद भाषा संस्कृतं भुवन भाषा संस्कृतं भवन भाषा संस्कृतं भरत भुवि परिलसित काव्य मनोज्ञ भाषा।